चन्द्रमास्तं ब्रह्मभूर्भुवस्सु भवो गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परधरः अर्थेन तारेण दत्तम् एतत्सवमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् समन्विता सन्धिः सैषा गणेशविद्या गणकऋषिः निष्ठगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रणतपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विद्महे शिवसुताय मूर्तये नमः एतदर्थवर्वशेषयोगीने स ब्रह्मभूयाय कल्पते स सर्वविघ्नेन भाज्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमदीयानो दिवसकृतं पापं नाशयति प्रातरदीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो भवति सर्वत्रादीयानो अपरिज्ञो भवति धर्मार्थकाममोक्षं च विन्दते इदमदर्वशेषमशिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते कर्तव्यमेन साधयेत् अनेन गणपतिमभिषिञ्चति स वास्ते भवति चतुर्थ्यामनष्टं जपति च विद्यावत् यच्च सर्वणवाच्यं ब्रह्माद्यावरणं विद्यां न बिभेति कदाचित्